अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः।
तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्
अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः।
नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं
व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः।
नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम् अखण्डविष्णुकार्यं व्यासनेन
चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्। अखण्डविष्णुकार्यं व्यासनेन चराचरं तत्पदं दर्शितं येन तस्मै श्रीलक्ष्म्याय नमः। नारायणं नारायणं नारायणम्।